नमस्ते प्रिय प्रेक्षक अत्र कल्याणवर्मणा विरचितात् सारावली नाम ग्रन्थात् एकोनविंशतितम अध्यायात् समुद्धृतः एकादशतमः श्लोकः अहमत्र पठामि। विक्रमगै सप्तखगैः सोदरहीनश्च दुर्मतिर्बधिरः एवं चतुर्थगृहगैः विमातृगो अबन्धुरसुखः स्यात्। अत्र श्लोकेऽस्मिन् जातः नरः सप्तग्रहाः अस्य नरस्य विक्रमभावे यदि वर्तते तर्हि स्वयं नरः कीदृशः भवति? सः सोदरहीनश्च भवति, सः स्वसोदरैः हीनः भवति, सः सहोदररहितः भवति इत्यर्थः। पुनः सः बधिरः भवति, सः श्रवणशक्तिरहितः श्रोत्रशक्तिरहितः भवति इत्यर्थः। पुनः सः दुष्टमतिः भवति, दुष्टामतिः यस्य सः दुष्टमतिः सः दुष्टबुद्धिः भवति इत्यर्थः। अतः ज्योतिषस्य तृतीयभावे वर्तमानानां भावानाम् अशुभत्वमेव सप्तग्रहाः यदि तृतीयभावे वर्तते तर्हि भविष्यति। पुनः यदि सप्तग्रहाः चतुर्थभावे भविष्यति तर्हि सः विमातृगः भवति। विगतः माधा यस्य सः विमादा विमातृगः मातृरहितः भवति इत्यर्थः। पुनः सः अबन्धुः भवति, नास्ति बन्धुः यस्य सः अबन्धुः, सः बान्धवहीनः भवति इत्यर्थः। पुनः सः असुखः स्यात्, नास्ति सुखं यस्य सः असुखः, सः सुखरहितः भवति इति अर्थः। अत्र सुयोगः न भवति, एषः योगः। धन्यवादः।